नमो नमः। श्वदिने गुरुवासरे संपूर्ण महाराष्ट्र राज्ये महानगरपालिकायां मतदानम् अस्ति। तदर्थं निर्वाचनं भवति। सर्वनागरिकाः निर्विघ्नं स्वमतदानस्य अधिकारं निर्वहन्तु। तस्मात् सर्वकारपक्षतः निर्वाचन अवकाशम् उद्घोषितं वर्तते। लोकतन्त्रे अस्माकं संविधानुसारं स्वतन्त्रतया निर्भयतया च मतदानकरणम् अस्माकं पवित्रं कर्तव्यमस्ति। अस्माभिः तादृशप्रत्याशे चयनं भवतु यः कास्मिन् अपि विधि असम्मत कार्ये सत्यग्नेः नास्ति तथा च शिक्षा संपन्नः अस्ति। राजनैतिकपथविचारः तु अत्र गौण विद्यते। प्रधानं तु निष्कत्यङ्कं प्रत्याशी यः सेवेत् प्रामाणिकतया तथा निष्कापूर्वकम्। अतः स्वस्य अमूल्यमतं दत्त्वा त्वं संविधानिकं लोकतान्त्रिकं कर्तव्यं सम्यक् प्रकारेण निर्वहन्तु इति मम प्रार्थनायाः। जय हिंद, जय महाराष्ट्र।